ॐ श्रौत्रार्हन्ति च निरूण्यैर्महर्षिभिरहृदिमन्तोऽष्टूयमानोऽप्यगुणो विभुर्विजयतेतराम् पूर्वार्धे कथितास्तुर्यपञ्चमाध्यायवर्तिनः प्रत्यया अथ कथ्यन्ते तृतीयाध्यायगोचराः। नमः सर्वेभ्यः श्रोतृभ्यः। अस्माभिः गाथापाठे यद्यत् पठितं तद् एकवारं स्मरामः। वयं वैयाकरणसिद्धान्तकौमुदी इत्याख्यस्य ग्रन्थस्य तत्र पूर्वकृदन्तप्रकरणं पठन्तः स्मः। प्रकरणस्यास्य अस्माकं क्रमे पञ्चविंशतितमः पाठः गतपाठः प्रवृत्तः। अत्र सर्वादौ अस्माभिः सूत्रं पठितं क्षुब्धस्वान्तध्वान्तलग्नं लिष्ट विरुद्धभाण्डबाढानि मन्थमनस्तमस्सक्ता विस्पष्टस्वरानायासभृशेषु। अत्र क्षुब्धादयः अनिट्काः मन्थादिषु अर्थेषु निपात्यन्ते इति सूत्रस्य अर्थः ज्ञातः। तत्र मूले साक्षादुक्तमेव क्षुब्धादीन्यष्टौ अनिट्कानि निपात्यन्ते समुदायेन मन्थादिषु वाच्येषु। ततः द्रवद्रव्यसम्पृक्ताः सक्तवः मन्थः मन्थनदण्डश्च। क्षुब्धः मन्थश्चेत् स्वान्तं मनः ध्वान्तं तमः लग्नं सक्तं निष्ठानत्वमपि निपातनात् म्लिष्टम् अविस्पष्टं विरुद्धः स्वरः। पुनः म्लेच्छ्रुरेभ्रि अनयोः उपधायाः इत्थमपि निपात्यते इत्युक्तम्। अतः तत्र म्लिष्टं विरुद्धः इत्यादयः प्रयोगः इति प्रयोगद्वयं तत्र उपधा इत्वनिपातनपूर्वकम् अस्माभिः दृष्टं। ततः तत्र भाण्डम् अनायाससाध्यः कषायविशेषः माधवस्तु नवनीतभावात् प्रागवस्थापन्नं द्रव्यं भाण्डमिति वेदभाष्ये आह। बाढं भृशम् इत्यादीनि उदाहरणानि साधितानि। अन्यत्र तु क्षुभितम् इति नाम यत्र इडागमः न भवति तत्र तु अर्थभेदः भवति। तर्हि पश्यन्तु, इडागमकारणात् इडागमस्य सत्त्वेन असत्त्वेन चापि अर्थभेदाः इत्थं भवन्ति। ततः क्षुब्धः राजा इति प्रयोगः आगमशास्त्रस्य अनित्यत्वात् राजार्थे साधितः, नाम क्षुब्ध इति प्रयोगः। ततः स्वनितं ध्वनितं लगितं मलेच्छितं विरेभितं फणितं बाहितम् इत्यादयः अन्ये अपि प्रयोगाः अत्र साधिताः। तदनन्तरं धृषि शशी वैयात्य इति सूत्रं पठितम्। एतौ निष्ठायाम् अविनये एव अनिटौ स्तः इति उक्तं। धृष्टः विशस्तः अविनीतः इत्यर्थः। अन्यत्र तु धर्षितः विशसितः इति उदाहरणद्वयं भिन्नार्थे दृष्टं। ततः तत्र उक्तं भावादिकर्मणोस्तु वैयात्ये धृषिर्नास्ति अतएव नियमार्थमिदं सूत्रमिति वृत्तिः। धृषेः आदित्वे फलं चिन्त्यमिति हरदत्तः माधवस्तु भावादिकर्मणोः अवैयात्यविकल्पमाह धृष्टं धर्षितमिति हरदत्तमाधवयोः माधवहरदत्तयोः मतं पुरस्कृत्य तत्र मूले उक्तः विचारः अस्माभिः व्याख्यायां सकारणम् अवगतः, मतभेदश्च स्फुटः अवगतः। ततः दृढस्थूलबलयोः इति सूत्रं पठितं। स्थूले बलवति च निपात्यते दृढ इति शब्दः इति सूत्रस्य अर्थः दृष्टः। अत्र दृह इति धातुः वा वृद्ध्यर्थकः भवति। तस्य इटः अभावः तस्य च ढत्वं हस्य लोपः इदितः न लोपश्च एते विषयाः अत्र निपात्यन्ते इति मूले एव उक्तम्। यत्र तु इडागमः भवति तत्र तु दृहितः दृंहितः इति प्रयोगः भवति, परन्तु अर्थभेदः भवति। ततः प्रभुः परिवृढः इति
सूत्रम् अस्माभिः पठितम्। अत्र प्रभ्वर्थे एवं प्रभ्वर्थे पूर्वं तु स्थूलबलयोः अर्थे दृढशब्दः निपातितः, अत्र तु प्रभ्वर्थे परिवृढशब्दः निपातितः भवति। तत्र बृहव्रीहि वृद्धौ निपातनं प्राग्वदित्युक्तं, परिवृहितः परिबृंहितः अन्यः इति तत्र उक्तम्। ततः कृच्छ्रगहनयोः कषः इति अग्रिमं सूत्रम् अस्माभिः पठितं। कषः निष्ठायाः इण न स्यात् एतयोः अर्थयोः नाम कृच्छ्रगहनयोः इति तत्र उक्तं। कष्टं दुःखं तत्कारणं च स्यात् कष्टं कृच्छ्रमाभीलमिति कृच्छ्रशब्दस्य अर्थः उक्तः। उदाहृतं कष्टो मोहः, कष्टं शास्त्रम् इति। दुरवगाहमित्यर्थः। गहनार्थे कष्टं शास्त्रम् इति उदाहृतम्। कषितम् अन्यत् नाम यत्र इडागमः भवति, इडागमसहितस्य रूपस्य तु अर्थः भिन्नः भवति इति पठितं। ततः घुषिरविशब्दने इति सूत्रं पठितं। घुषिर्निष्ठायाम् अनिट् स्यात्, अविशब्दने अर्थे गम्यमाने इति सूत्रस्य अर्थः दृष्टः। घुष्टा रज्जुः इति तत्र साधितः प्रयोगः घुष्टा इति। अविशब्दनत्वं यदि न गम्यमानं भवति तदा तु इडागमः भवत्येव। घुषितं वाक्यम् इति शब्देन प्रकटीकृताभिप्रायम् इति अर्थः तत्र तस्य दृष्टः। एतानि सूत्राणि गते पाठे पठितानि। गतपाठस्य अन्ते व्याख्यायाः पङ्क्तयः इत्थमासन्। प्रभौ परिवृढः प्राग्वदिति, तकारढत्वस्य हलोपस्य चेत्यर्थः, कृच्छ्रगहनयोः, कृच्छ्रशब्दो दुःखे तत्कारणे च वर्तते, कष्टं दुःखं तत्कारणं चेति, स्यात् कष्टं कृच्छ्रमाभीलम् इत्यमरकोशवाक्यं। दुःखकारणे उदाहरति कष्टो मोह इति, गहने उदाहरति कष्टं शास्त्रमिति, गहनशब्दं विवृणोति दुरवगाहमिति। घुषिरविशब्दने घुष्टारज्जुरिति उत्पादितेत्यर्थः। आयामितेति वा शब्देन अभिप्रायप्रकाशनं विशब्दनं तदाह शब्देनेति इति। एतावत् पर्यन्तं व्याख्याभागं वयम् अत्र पठितवन्तः। अपि च यथा वयं जानीमः, वयं सद्यः सप्तमाध्यायस्य द्वितीयपादे इट्सम्बद्धं विचारं कुर्वन्तः स्मः। इडभावम् इड्भावं च विचारयन्तः स्मः। अयं पञ्चविंशः पाठः अस्माकं क्रमे पूर्वकृदन्तप्रकरणस्य प्रवृत्तः अभूत्। अधुना तावत् अस्मत्क्रमे पूर्वकृदन्तप्रकरणस्यास्य षड्विंशः पाठः आरब्धः भवति। तत्र अग्रिमं सूत्रम् अधुना अस्माभिः पठनीयं वर्तते। मूले व्याख्यायाञ्च सूत्रं दृश्यते, अर्धेः सन्निविभ्यः इति। तत्र अर्धेः इति पञ्चम्यन्तं भवति, सन्निविभ्यः इति पञ्चम्यन्तम् इत्यपि पञ्चम्यन्तं पञ्चमी विभक्तेः बहुवचनान्तं भवति। संच निश्च विश्च सन्निवयः तेभ्यः सन्निविभ्यः इति अत्र विग्रहः ज्ञेयः। प्रकृतसूत्रं प्रति शीतितो निष्ठायाम् इत्यतः निष्ठायाम् इत्यनुवर्तते। नेड्वशीकृति इत्यतः नेट् इति च अनुवर्तते। एतत् पदद्वयम् अनुवर्तते, न इट् नेट्। तत्र मूले सूत्रार्थः प्रदत्तः वर्तते, सः द्रष्टव्यः। एतत् पूर्वात् अर्धेः निष्ठायाः इण न स्यात् इति भवन्तः स्मरेयुः। अर्धधातुः अस्माभिः गत्यर्थकः, याचनार्थकः, हिंसार्थकश्च पूर्वं पठितः। भुवादौ गतौ याचने च चुरादौ हिंसार्थकः, एवं खलु। अतः
यदि तस्मात् पूर्वं सम् इति उपसर्गः नि इति उपसर्गः वि उपसर्गः यदि अस्ति तर्हि निष्ठायाः इडागमः न भवति इति भावः। उदाह्रियते समर्णः व्याख्याता कथयति समर्ण इति कथयति सम् अर्ध त इति स्थिते रदाभ्यां निष्ठातो पूर्वस्य च रदाभ्यां निष्ठातो नः पूर्वस्य जतः इति निष्ठा तस्य पूर्वदकारस्य नत्वं ततः णत्वं केन रसाभ्यां नोणः समानपदे यतः साक्षात् रेफात् परतः एव नकारः वर्तते खलु अतः नि उपसर्गपूर्वकतया न्यर्णः इडभावः तद् इडागमः प्राप्तः भवति परन्तु तस्य नाम तद् आर्धधातुकस्य इडबलादेः एतेन प्राप्तः भवति परन्तु निषिध्यते। नि अर्ण अत्र यणसन्धिः भवति न्यर्णः वि उपसर्गपूर्वकतया व्यर्णः इति भवति। अग्रे कथयति अर्दितोऽन्यः सम्यक् अर्धेः सन्निविभ्यः तर्हि प्रकृते उपसर्गाणां योगः यदि न भवति तर्हि तु इडागमः भवत्येव। नाम समादि उपसर्गपूर्वकत्वम् अस्य धातोः न भवति तर्हि तु इडागमः भवत्येव। अपि एतत् उपसर्गत्रयं विहाय कदाचित् अन्यः उपसर्गः स्यात् तदापि इडागमः भवेदेव। एतेषु त्रिषु उपसर्गेषु विद्यमानः कश्चन अन्यतरः अत्र अर्धधातोः पूर्वं प्रयुज्यते चेत् इण् न भवति। अर्थभेदोऽपि भवेदेव खलु यतः उपसर्गप्रयोगकारणात् अर्थः अर्थान्तरं गच्छेत् उपसर्गाभावे अर्थान्तरं स्यात् अतः एव उक्तवान् अर्दितोऽन्यः सम्यक् इति एतावान् विशेषः अस्मिन् सूत्रे भवति। इदानीं वयम् अग्रिमं सूत्रं पश्यामः। तत्र मूले व्याख्यायाञ्च अग्रे सूत्रं दृश्यते अभेश्चाविदूर्ये इति। एवं खलु तत्र अभेः इति पञ्चम्यन्तं पदं च इति अव्ययपदम् अविदूर्ये इति सप्तम्यन्तं पदं भवति। नैव आविदूर्ये इति सप्तम्यन्तं पदं भवति। आविदूर्ये इति कुतः इति चेत् व्याख्यातारं पश्यन्तु किं कथयति। अविदूरस्य भावः आविदूर्यम् एवं खलु तस्मिन् गम्ये अभेः परः अर्दिः अनिट्क इत्यर्थः। एवं खलु श्वीद्लो निष्ठायाम् इत्यतः निष्ठायाम् इति अपि च नेड्वशीकृति इत्यतः नेट् अर्धेः सन्निविभ्य इत्यतः अर्धेः इति च अनुवर्तते इति भावः। कथयति व्याख्याता सामीप्ये इत्येव तु नोक्तम् अनतिदूरस्य सङ्ग्रहापत्तेः तत्सूचयन्नाह नातिदूरमिति। मूले उदाहरणम् अस्ति खलु अभ्यर्णम् अभिपूर्वकात् अदधातोः क्तप्रत्यये प्राप्तः इट् निषिद्धः ततः यणं भवति णत्वादिकं कृत्वा विभक्तिकार्यं कृत्वा अभ्यर्णम् इति रूपं जायते। तत्र अभ्यर्णम् इत्यत्र एकः विशेषः मया गते सूत्रे नोक्तः सः मम बुद्धौ अधुना आगतः। नाम इदानीं नत्वं द्वयोः स्थाने भवति खलु धातोः दकारस्य क्तप्रत्ययस्य च तकारस्य। तर्हि णकारः क्व गतः? सर्वत्र एकः एव णकारः दृश्यमानः अस्ति खलु इति चेत् प्रकृते झरोझरिसवर्णे इत्यनेन हलः परस्य झरः लोपः स्यात् झरि परतः पूर्वनकारस्य लोपः अवगन्तव्यः सर्वत्रापि। अस्तु
एवञ्च अभ्यरणम् इत्यत्र प्रकृतमनुसरामः। कथयति नातिदूरम् आसन्नं वा। आविदूर्ये, अविदूरस्य भावः आविदूर्यम् इत्युक्तम्। अतिदूरम् अपि नास्ति, आसन्नं नाम सन्निकटे अपि नास्ति इति भावः। एवं खलु। अभ्यर्दितम् अन्यत्, एवं खलु। तर्हि अस्य अभ्यर्णम् इत्येतस्य अर्थः दृष्टः खलु। नाम बहु समीपे अपि न, बहु दूरे अपि न, तत् सम्यक्। अभ्यर्दितम् अन्यत्, अत्र तु इटः प्रसङ्गः अस्ति इति कृत्वा, नाम आविदूर्यार्थः नास्ति इति कृत्वा इडपि न भवति, अथवा क्षन्तव्य इट् भवति, अतः तस्य अर्थः भिन्नः भवति इति भावः। नाम इटः निषेधः अत्र न प्रवर्तते, इडागमः भवत्येव इति भावः। समीचीनम् इति एतावान् विशेषः अस्मिन् सूत्रे वर्तते। अग्रिमं सूत्रमधुना पश्यामः। व्याख्याता कथयति णेरध्ययने, मूले पश्यामश्चेत् णेरध्ययने वृत्तम् इत्यस्ति। साक्षात् अग्रिममेव सूत्रमस्ति, अष्टाध्याय्यामपि गतसूत्रापेक्षया। सूत्रे णेः इति प्रथमं पदं भवति, षष्ठ्यन्तं भवति। अध्ययने इति सप्तम्यन्तं, सप्तमी विभक्तेः एकवचनान्तं भवति। वृत्तम् इति प्रथमान्तं भवति। तत्र प्रकृतसूत्रे अर्थः द्रष्टव्यः। अग्रे व्याख्याता कथनस्य णिलुक्चेति मूले द्रष्टव्यम्। ण्यन्तात् वृत्तेः क्तस्य इडभावः णिलुक्च अधीयमाने अर्थे, एवं खलु। तत्र मम पुस्तके अधीयमाने अर्थे एतदनन्तरं पूर्णविरामः न दृश्यते, सः स्थापनीयः। यदि भवतां पुस्तके अपि तथा अस्ति तर्हि स्थापयन्तु, अस्ति यदि तर्हि सम्यक् भवति, नाम स्पष्टता भवति। सम्यक्। तदेव नेड् वशीकृति इत्यतः नेट्, शीतो निष्ठायाम् इत्यतः निष्ठायाम् इति च अत्र अनुवर्तनीयम्। एवं खलु। व्याख्यातः णिलुक्चेति, णिलोपे तु लघुपदगुणः स्यात् इति भावः। नाम एते विषयाः अत्र निपात्यन्ते इति भावः। क्व वृत्तशब्दे, सम्यक्। क्तप्रत्ययपरतः इटः अभावः, अपि च णेः लुक्, स्पष्टमुक्तं खलु मूले पश्यन्तु। ण्यन्ताद्वृत्तेः क्तस्य इड अभावः, इटः अभावः, णिलुक् च निपात्यते इति शेषः। परन्तु अधीयमाने अर्थे व्याख्याता कथयति अधीयमान इति सूत्रे अध्ययनशब्दः कर्मणि ल्युडन्तः इति भावः। सम्यक्। तर्हि किम् उदाहरणं किं? वृत्तं छन्दः, एवं खलु। कथयति छात्रेण सम्पादितम् अधीतमिति यावत्। वृत्तम् अर्थात् अधीतम् अथवा छात्रेण सम्पादितं किं छन्दः, नाम तस्य अध्ययनं कृतम् इति भावः। अध्ययने वृत्तम् इति। अन्यत्र तु वर्तिता रज्जुः, एवं तत्र अधीयमानार्थः यदि नास्ति तर्हि तु इडागमः भवत्येव, आर्धधातुकस्य इडबलादेः इत्यनेन। समीचीनम् इति अयं कश्चन विशेषः अस्मिन् सूत्रे भवति। अग्रिमं सूत्रं पश्यामः। मूले व्याख्यायां च सूत्रं दृश्यते अग्रे। श्रितं पाके इति।
श्रितम् इति प्रथमान्तं पाके इति सप्तम्यन्तं पदं भवति। तत्र इदमपि नैव, इदं तु सूत्रं षाष्ठं वर्तते, अवधानं कर्तव्यं। तत्र कथयति व्याख्याता, श्रापाके घटादिः, नाम घटादिः अयं भवति धातुः। तस्मात् हेतुमण्णिचि पुकि मित्वात् ह्रस्वे, मितां ह्रस्वः एवं खलु, श्रपि इति भवति इति स्थितिः। सम्यक्। श्राति श्रपत्योरिति मूले पश्यन्तु। श्राति श्रपत्योः क्ते श्रुभावः निपात्यते। क्षीरः विषोः पाके, क्षीरहविषोः पाके, क्षीरञ्च हविश्च तयोः इतरेतरयोगद्वन्द्वः वर्तते। क्षीरहविषोः पाके। व्याख्याता कथयति, श्रातिशपत्योरिति अण्यन्तस्य अण्यन्तस्य च श्राधातोरित्यर्थः। क्षीरहविषोरिति एतच्च वार्तिकाल् लभ्यते, नाम भाष्ये वार्तिकमस्ति, तस्मादयमर्थः लभ्यते। अण्यन्तं व्याचष्टे नाम व्याख्याति, स्वयमेव विक्लिन्नमिति मूले पश्यन्तु। श्रितं क्षीरं स्वयमेव विक्लिन्नं पक्वं वा इत्यर्थः खलु। विक्लिन्नं नाम स्वयमेव तस्य क्वथनं जातमिति भावः, अथवा पक्वं वा इति अर्थः। व्याख्याता अग्रे कथयति, श्राधातुः अण्यन्तः पाके वर्तते, पाकश्चात्र विक्लित्रेव विवक्षिता, न तु तदनुकूलव्यापारः अपि। तथा च श्राधातोर्विक्लित्तौ अकर्मकत्वात् गत्यर्थाकर्मकेति कर्तरि क्तः। तथा च क्षीरं विक्लित्याश्रयः इति फलितं। ततः णिचि विक्लित्यनुकूलव्यापारार्थकपचिना समानार्थकात् श्रपि इति, नाम णिचीदम् उच्यमानमस्ति अधुना, श्रपि इत्यस्मात् कर्मणि क्तप्रत्ययफलितमाह पक्वमिति। एवं खलु। शब्दः समानः एव, परन्तु अर्थभेदः, द्रष्टुं शब्दः समानः एव, परन्तु अर्थभेदः अस्ति। यतः अण्यन्तस्यापि स्थाने श्रुभावः खलु निपात्यमानः अस्ति, एवं खलु। तद् प्रयोगं दृष्ट्वा एतादृशः अर्थः क्रियते। नाम श्राति शपत्योः, नाम श्राति इति अण्यन्तस्य स्थाने अपि, शपि इति णिन्तस्य स्थाने अपि अयं श्रुभावः भवति। एतादृशव्याख्यानञ्च लक्ष्यानुरोधं भवति। यतः लक्ष्यं श्रितं क्षीरम् इत्येतस्मिन्नपि अर्थे अस्ति, श्रितं क्षीरं विक्लिन्नम् इत्यस्मिन्नपि अर्थे अस्ति, श्रितं क्षीरं पक्वम् इत्येतस्मिन्नपि अर्थे अस्ति इति भावः। सम्यक्। व्याख्याता कथयति, क्षीराज्यहविषान् श्रितम् इत्यमरस्य तु प्रमादः एव। एवं खलु। क्षीरहविषोः इति वार्तिकविरोधात् अमरकोशकारः अत्र खण्डितः। वार्तिककारस्य विरोधो भवति खलु। मूले कथयति, तत्र क्षीरहविर्भ्याम् अन्यत्तु श्राणं शपितं वा इति। न क्षीरार्थात् हविरार्थाच्च भिन्नं यदि, तत्र तु श्राणं शपितं वा, श्राणम् इति किमपि तैदादिकमन्यद् यदि अस्ति, शपितम् इति ण्यर्थे। अपि पक्वम् इत्यत्र कः अर्थः? श्रितं पक्वम् इति पूर्वम् उदाहरणे, पक्वं नाम हविः पक्वं, विक्लिन्नं नाम क्षीरं तत्र श्रितं नाम पक्वम् इत्यर्थः खलु। श्रितं हविः
इति चेत् पक्वम् इत्यर्थः। तत्र उभयथापि अर्थं पुरस्कृत्य अस्माभिः उदाहरणसङ्गतिः द्रष्टव्या। समीचीनम् इति श्रुतं पाके इति सूत्रगतः एतावान् विशेषः अत्र भवति। समीचीनम्। अधुना अग्रिमं सूत्रं पश्यामः। तत्र मूले व्याख्यायाञ्च अग्रे यदिदं सूत्रं दृश्यमानम् अस्ति तद् अस्ति वादान्तशान्तपूर्णदस्तस्पष्टच्छन्नज्ञप्ताः इति। सम्यक् सूत्रस्य पदविभागम् आदौ पश्यामः। सूत्रे प्रथमं पदं भवति वा, द्वितीयं पदं भवति दान्तशान्तपूर्णदस्तस्पष्टच्छन्नज्ञप्ताः इति। दान्तश्च शान्तश्च पूर्णश्च दस्तश्च स्पष्टश्च छन्नश्च ज्ञप्तश्च दान्तशान्तपूर्णदस्तस्पष्टच्छन्नज्ञप्ताः इतरेतरयोगद्वन्द्वः अत्र भवति। सम्यक्। षष्ठाध्यायं प्रति गत्वा ततः पुनः सप्तमाध्यायस्य द्वितीयपादस्य मध्ये एव प्रविष्टवान् अस्ति ग्रन्थकारः। इतः पूर्वं षड्विंशं सूत्रम् अणेरध्ययने वृत्तमिति पठितम्। अधुना इदं वादान्तशान्त इत्यादिसूत्रं सप्तविंशं सूत्रं तस्मिन्नेव पादे अस्ति। समीचीनम्। मूले किं कथयति सूत्रार्थम्? एते णिचि निष्ठान्ता वा निपात्यन्ते। णिच अण्यन्तेभ्यः एतेभ्यः निष्ठान्ताः नाम णिचि नाम हेतुमण्णिचि अथवा कथञ्चिदपि णिचि एते निष्ठान्ताः निपात्यन्ते। किं किमत्र निपात्यते तत्तु वक्ष्यते। व्याख्याता कथयति नाम णिचिति अर्थः कुतः लब्धः तद् व्याख्याता कथयन्नस्ति। अणेरध्ययने वृत्तम् इत्यतः अणेरित्यनुवर्तते। कथयति दमुषम उपशमे अण्यन्ताभ्याम् इडभावो निपात्यते। अनुनासिकस्य दीर्घः अणिलोपस्तु न स्थानिवत् निपातनात् दीर्घविधौ तन्निषेधात्। सम्यक्। दान्तः इति शब्दः निपात्यते। दान्ते एतदेतत् निपातितम् इत्युक्तम्। द्वितीयशब्दः सूत्रे कः दृश्यते? शान्तः। अत्रापि तद्वदेव उक्तमेव खलु। दमुषमु उपशमे अत्र एवमेव नाम उभयोः विवरणं व्याख्यात्रा पूर्वं युगपदुक्तं। पूर्णशब्दविषये कथयति पूरीयाप्यायने अण्यन्तात् क्तः इडभावो निपात्यते अणिलोपः। रात् परत्वान्नत्वं केन निष्ठातो एतद् रदाभ्यां निष्ठातो नः पूर्वस्य चतः नत्वं पूर्णः पूर्णे शब्दः सिद्धः भवति। अग्रे कथयति एतेन नध्याख्यापूर्वमूर्च्छिमताम् इति सिद्धे पूर्णग्रहणं व्यर्थम् इत्यपास्तम्। पूरीधातोरण्यन्तात् पूर्णरूपार्थत्वात् इति पूर्णशब्दसन्दर्भे अयं विशेषः अत्र उक्तः। अग्रे कथयति दसु उपक्षये कथयति तत्र मूले दस्त इति अस्ति खलु। कथयति अण्यन्तात् इडभावो निपात्यते नाम इट् प्राप्तः भवति सर्वत्रापि परन्तु तस्य अभावः निपात्यते। उपधा वृद्ध्यभावश्च अणिलोपः दस्तः धातुः दसु उपक्षये इति। ततः स्पशबाधने इत्यस्ति अग्रे नाम तत्र स्पष्टशब्दः अस्ति खलु सूत्रे स्पष्ट। तत्र धातुः स्पशबाधने कथयति अण्यन्तात् क्तः इडभावः निपात्यते उपधा वृद्ध्यभावश्च अणिलोपः स्पष्टम्। स्पष्टम् इति सिद्धं भवति इति भावः। स्पष्टम् इति शब्दः व्याख्यात्रा अथवा मूले वा असकृत् प्रयुक्तः वर्तते। यदा नीचैरुदात्तः स्पष्टं तस्य सिद्धिः अद्य दृष्टा। स्पशबाधनार्थकः अत्र धातुः भवति। धातूनाम् अन्योपि अर्थः अर्थान्तरमपि अत्र गृहीतुं शक्यते।
ततः छन्नशब्दः अस्ति मूले, व्याख्याता कथयति छद अपवारणे अण्यन्तात् कः ईडभावः वृद्धिभावश्च निपात्यते णिलोपः रदाभ्यामिति नत्वं छन्नः इति सिद्ध्यति इत्यर्थः। अन्ते ज्ञप्त इति दृश्यते खलु शब्दः, व्याख्याता कथयति ज्ञपमित्य इति चुरादिणन्तात् क्तः ज्ञपमित् च इति धातुः पूर्वं पठितः खलु गणसूत्रत्वेन, सः धातुरपि गणसूत्रत्वेनापि निर्देशः तत्र वर्तते। कथयति इडभावः णिलोपः इति कैयटः ज्ञप्तः इति रूपम् अत्र सिद्धं भवति। पक्ष इति मूले पश्यन्तु, पक्षे दमितः शमितः पूरितः दासितः स्पाशितः छादितः ज्ञापितः। कथयति निपातनाभावपक्षे इत्यर्थः। दमितशमित इति अमन्तत्वेन मित्वात् ध्रस्वः ज्ञापितति अचौरादिकस्य रूपं, चौरादिकस्य तु ज्ञमिदित्येव, नाम मितामह्रस्व इति भवति इति भावः। ऋष्यमत्वर अस्तु अस्तु अस्तु, अग्रे इदानीम् अग्रिमं सूत्रं पठनीयं वर्तते, व्याख्यात्रा इङ्गितं कृतं ऋष्यमत्वरा। ऋष्यमत्वरसङ्घुषा स्वनाम् इति अस्ति अग्रिमं सूत्रम्। अत्रैव पादे इदम् 28 सूत्रं भवति। सूत्रे प्रकृते एकमेव पदं वर्तते, षष्ठीविभक्तेः बहुवचनान्तम्। ऋषिश्च अमश्च त्वरश्च सङ्घुषश्च आस्वञ्च, एवं खलु। ऋष्यमत्वरसङ्घुषा स्वनः तेषां, ऋष्यमत्वरसङ्घुषा स्वनाम् इतरेतरयोगद्वन्द्वः अत्र भवति। तदेव व्याख्याता एतं द्वन्द्वं बोधयन्नस्ति एव। ऋषि अम त्वरसङ्घुष आस्वन येषां द्वन्द्वः णेरिति निवृत्तं, कस्मात् णेरध्ययने वृत्तं, कुतः व्याख्यानात्, अपि च पञ्चम्यर्थे षष्ठी कथं भवति सा, नाम एषा षष्ठी इति चेत् व्यत्ययेन भवति। तदाह एभ्य इति मूले अस्ति खलु, एभ्यः नाम ऋष्यादिभ्यः, एभ्यः निष्ठायाः इड्वा स्यात् इति सूत्रस्य अर्थः। तर्हि व्याख्याता कथयति वा स्यादिति, तदेव गतसूत्रं पठितं खलु, वा दान्त इत्यतस्तदनुवृत्तेरिति भावः, ततः अनुवर्तते इति। रुष्टः ऋषितः कथयति तीषसः इति ऋषो वेट्कत्वात् यस्य विभाषा इति निषेधे प्राप्ते पुनः अयं विकल्पः आरब्धः अस्ति, प्राप्ते विकल्पोऽयम् इति कथयति व्याख्यातः। सम्यक्। अम् धातोः उदाहरणद्वयं मूले दृश्यते, आन्तः अमितः। कथयति अमगत्यादिषु क्तः, नवगत्यादिषु अर्थेषु अम इति भवति क्तप्रत्ययः, इडभावपक्षे अनुनासिकस्य इति दीर्घः, एवं खलु। अनुनासिकस्य कुज्झलोः इत्यनेन दीर्घो भवति। अग्रिमः धातुः त्वर इति अस्ति खलु, तूर्णः त्वरितः इति उदाहृतं खलु मूले, व्याख्याता अपि कथयन्नस्ति तूर्णः त्वरितः इति। ङित्त्वरा सम्भ्रमे इति वस्तुतः धातुः आदित्, क्तः इडभावपक्षे त्वर इति ऊढ्, सम्यक्। तच्च अकाररेफयोः स्थाने भवति, अतः तत्र त्वर तत्र किं ङत्वरा सम्भ्रमे त्वर इति अवशिष्यते खलु, इडभावे ज्वरत्वर इति ऊट्, तर्हि तूर्णः इति अस्ति खलु रूपं। तर्हि त्वर इत्यत्र इत्येतस्मिन् अकारसहितस्य वकारस्य स्थाने उ इति भवति, अतः तूर् इति अवशिष्यते। एतत् सर्वं पूर्वं पठितमस्ति अस्माभिः। कथयति रदाभ्याम् इति नत्वम् अणत्वं, तूर्णः त्वरितः, यस्मिन् पक्षे
इट् भवति, तस्मिन् पक्षे तु त्वरितः इति भवति। अग्रे कथयति आदितश्च इति नित्यम् इणनिषेधः प्राप्ते विकल्पोऽयम्। एवं खलु। अग्रे कथयति व्याख्याता आदित्वस्य तु फलम् आत्मने पदमात्रम् इति कथयति अग्रे। तदाह मूले उक्तमस्ति खलु अस्य आदित्वे फलं मन्दम् इति कथयति। तथा च एदविरुद्धौ इत्यादिवत् ह्रस्वानुबन्धत्वमेव न्याय्यमिति भावः। एवं खलु नाम आदित्करणम् अत्र आदित्करणापेक्षया ह्रस्वानुबन्धत्वमेव नाम अदित्करणमेव वरम् इति अस्य वचनस्य अभिप्रायः। यद् मूले उक्तमस्ति अस्यादित्वे फलं मन्दम्। आत्मनेपदं कथं तत्र अनुदात्तङ्गित आत्मनेपदं नाम आकारः अनुदात्तः, तस्मात् आत्मनेपदत्वं भजते। किमर्थं गौरवं कर्तव्यं, ह्रस्वः एव पठ्यताम् इति भावः। ततः अग्रे कथयति सङ्घुष्टः सङ्घुषितः इति सूत्रे अयमपि अस्ति खलु धातु घुषास्वनाम् इत्युक्तं खलु, घुष् इत्यपि अस्ति। व्याख्याता कथयति घुषिरविशब्दने इति घुषेः सम्पूर्वस्य नित्यम् इणनिषेधः प्राप्ते विकल्पोऽयम्। सम्यक्। अग्रे आस्वान्तः आस्वनितः इति अस्ति खलु। व्याख्याता कथयति आङ् पूर्वस्वनेः क्तः स्वनधातुः भवति। कथयति इडभावपक्षे अनुनासिकस्य कुज्झलोः क्ङिति। एवं खलु। कथयति इति दीर्घः। अग्रे कथयति क्षुब्धस्वान्त इति निपातनं तु आङ्पूर्वस्य स्वनेर्न भवति परत्वात् अस्यैव विकल्पस्य प्राप्तेः इत्याहुः। नवा इति सूत्रभाष्ये तु नवादान्त नवा इति किं सूत्रं, प्रायः वादान्तपान् इति एव स्यात् वा इति द्रष्टव्यं। प्रायः नवेति विभाषा इति वक्तुम् इष्यते वा इति भाति मम। अतः तत्रत्यं भाष्यमेकवारं द्रष्टव्यम्। एवं खलु। यदि तत्र एषा पङ्क्तिः लभ्यते तर्हि व्याख्यातः नवेति विभाषा इत्येव अत्र वक्तुम् इष्टम् इति अवगन्तव्यं। कथयति नवा इति सूत्रभाष्ये तु सङ्घुषा स्वनोर्विषये उभयत्र विभाषा इत्युक्तं, प्रायः नवेति विभाषा इत्येव। अस्तु। आम्, अयं विशेषः, एतावान् विशेषः अस्मिन् सूत्रे भवति। अधुना अग्रे मूले व्याख्यायाञ्च सूत्रं दृश्यते हृषेर्लोमसु इति। तत्र हृषेः इति पञ्चमी विभक्तेः एकवचनान्तं भवति। लोमसु इति सप्तम्यन्तं, सप्तमी विभक्तेः एकवचनान्तं भवति। तत्र तदेव अष्टाध्याय्यां साक्षात् अग्रिममेव सूत्रम् इदमपि भवति। शीतनिष्ठायाम् इत्यतः निष्ठायां नेडवशीकृति इत्यतः नेट् इति अनुवर्तते। वादान्त शान्त इत्यादिना इत्यस्मात् वा इति अनुवर्तते। सम्यक्। व्याख्याता कथयति लोमसु कर्तृषु इति बोध्यं, मूलसूत्रार्थः द्रष्टव्यः। वस्तुतः न तत्र नेड्वशीकृति इत्यतः इटः एव अनुवर्तनम्, इट् इति पदस्य एव अनुवर्तनं कर्तव्यं। न इत्येतस्य तु न क्रियते चेदपि विकल्पेन अभावपक्षोऽपि सिद्धो भवति। अस्तु। कः सूत्रार्थः? हृषेः निष्ठायाः इट् वा स्यात् लोमसु विषये। लोमानि ज्ञायन्ते खलु, लोमसु कर्तृषु इति बोध्यमिति व्याख्याता स्पष्टीकुर्वन् अस्ति। सम्यक्। तत्र हृष्टं हृषितं लोम इति अस्ति। व्याख्याता कथयति इदञ्च अजर्यम् इति सूत्रे भाष्ये स्पष्टं। किं? लोमसु कर्तृषु इति। अस्तु।
हृष्टं हृषितं लोमेति कथयति। गत्यर्थः कर्मक इति कर्तरिक्तः कर्तरिक्तप्रत्ययः अत्र भवति। रोमाञ्चितभूतमित्यर्थः। अस्माकं लोमानि तथा रोमाञ्चितानि जायन्ते खलु, किमपि आश्चर्यं दृष्ट्वा अथवा तादृशं किमपि श्रुत्वा इति। अत्र वार्तिकमस्ति विस्मितप्रतिघातयोश्च इति। लोमसु इत्युक्तं, परन्तु विस्मितार्थे प्रतिघातार्थे अपि तदेव व्याख्याता कथयति। वार्तिकमिदं हृषेर्निष्ठायाः इड्वा इति शेषः वा न वा। नाम विस्मितार्थे प्रतिघातार्थे च गम्यमाने हृषधातोः निष्ठायाः विकल्पेन इडागमः वक्तव्यः इति अर्थः। समीचीनं। हृषितो मैत्रः, विस्मितः प्रतिहतो वा इत्यर्थः। तत्र प्रसङ्गानुसारं निर्णेतव्यम्। अत्र प्रतिहतः वा विस्मितो वा इति। सम्यक्। अग्रे कथयति व्याख्या उदित्वादिति मूले पश्यामः। अन्यत्र तु हृषु अलोके उदित्वान् निष्ठायान् नेट् इति धातुः हृषु अलोके, अलोके इति नास्ति, अलीके इति अस्ति। मम पुस्तके ईषत् मात्रागतः दोषः जातः वर्तते, सम्यक् कुर्वन्तु। हृषु अलीके इति उदित् धातुः वर्तते। कथयति उदित्वान् निष्ठायां नेट्, नाम निष्ठायाम् इट् न भवति। हृषतुष्टौ इट्, तत्र तु इडागमः भवति। व्याख्याता कथयति उदितो वा इति क्त्वायां वेट्कत्वात् यस्य विभाषा इति नेडित्यर्थः, तथा अलीके अर्थे हृष्ट इत्येव। मृषा उक्तवान् इत्यर्थः इडिति। हृषतुष्टौ इट् इति उक्तवान् खलु, तत्र कथयति हृषतुष्टौ इति धातोः क्ते इडेव भवति इत्यर्थः, हृषितः तुष्ट इत्यर्थः। विस्मितप्रतिघातयोस्तु धातूनामनेकार्थत्वात् वृत्तिः। तत्र लोमसु विस्मितप्रतिघातयोश्च हृषु अलीके इत्यस्मात् यस्य विभाषा इति नित्यमनिषेधे प्राप्ते विभाषेयम्। हृषतुष्टौ इत्यस्मात् तु नित्यम् इट् प्राप्तौ विभाषा इति विवेकः। अस्तु, नाम धातुभेदमादाय इटः प्राप्तिः अप्राप्तिः अर्थञ्च पुरस्कृत्य अत्र चर्चिता वर्तते, तावदेव। इति एतावान् विशेषः प्रकृतसूत्रे प्रकृतवार्तिके च भवति। अग्रिमं सूत्रम् अधुना पठामः। कथयति अग्रे अपचितश्च मूले व्याख्यायाञ्च। अपचितः इति प्रथमाविभक्तेः एकवचनान्तं भवति। च इति अव्ययं भवति। तत्र मूले उक्तं खलु चायेर्निपातोऽयं वा, चायरि पूजानिशामनयोः इत्यस्ति खलु। तस्मात् निष्ठाप्रत्यये परतः विकल्पेन, नाम तस्य धातोः स्थाने तत्र चिभावः निपात्यते। विकल्पेन अयं चिभावः। कथमयमर्थः तद्व्याख्याता कथयति अपपूर्वस्य चियः ण्यन्तस्य निष्ठायां चिभावः निपात्यते इति भाष्यम्। तर्हि भाष्ये चायेः विषये नास्ति वा इति, एवं खलु। चायरि धातोः विषये भाष्ये नास्ति। भाष्ये तु चियः ण्यन्तस्य निष्ठायां चिभावः निपात्यते इति उच्यमानं वर्तते। तदाह चायेर्निपातोऽयमिति ओहो, तर्हि चायि इति चिधातोः ण्यन्तः अपि चायि इत्येव भवति। तत् चायरि इति नास्ति, अत्र चायरि इति धातुः नास्ति, परन्तु चिधातोः एव ण्यन्तः यः तस्य स्थाने पुनः चिभावः एव निपात्यते इति भावः विकल्पेन। अतः चिभावनिपातनपक्षे अपचितः, तदभावपक्षे अपचायितः इति भवति इति भावः। चायरि ऋद् धातुः नास्ति अत्र, तद्भिन्नः धातुः अस्ति। ची धातोः ण्यन्तस्य चायेः इति मूले उक्तं वर्तते।
तत्र पाठभेदः अपि दृश्यते। चायेर्निपातोऽयं क्वचित् चायतेर्निपातोऽयम् इत्यपि दृश्यते। अतः अस्माकं पुरतः तु यः पाठः अस्ति स एव आदर्तव्यः अस्माभिः। अस्तु, पाठान्तरचर्चा यदि यत्र अस्ति तर्हि कुर्याम्, अन्यथा अग्रे गच्छामः। पाठान्तराणि दृष्ट्वा तदनुसारं समन्वयनं कर्तव्यं भवतु। अग्रे मूले व्याख्यायाञ्च सूत्रं दृश्यते। प्यायः पी, तत्र प्यायः इति षष्ठ्यन्तं भवति, षष्ठीविभक्तेः एकवचनान्तं भवति। पी इति लुप्तप्रथमाकं भवति। षाष्ठम् इदं सूत्रं। व्याख्याता कथयति वास्यां निष्ठायां, मूले पश्यन्तु, पी वास्यां निष्ठायां कथयति शेषपूर्णमिदं विभाषाभ्यवपूर्वस्य इत्यतः विभाषेति स्फायः स्फी निष्ठायाम् इत्यतः निष्ठायाम् इति चानुवर्तते इति भावः। पीवास्यां निष्ठायां, तर्हि अग्रे उच्यते व्यवस्थितविभाषेयम् इति मूले उक्तं खलु। व्याख्याता कथयति व्यवस्थितविभाषेति अत्र व्याख्यानमेव शरणं, सोपसर्गस्य न इत्यादि भाष्ये स्पष्टं। तत्र मूलेपि कथयति खलु किं, तेन स्वाङ्गे नित्यं पीनं मुखं, तत्र पीभावः नित्यतया भवति। अन्यत्र प्यानः पीनः स्वेदः, प्यानः पीनः नाम प्रकृते नत्वन्नाम तदेव संयोगादेरातो धातोर्ण्वतः एवं खलु वा न वा? नैव, धातुः अत्र ओप्यायि इति अस्ति खलु, ओदितश्च, ओदितश्च इत्यनेन नत्वम्। अस्तु, तर्हि अन्यत्र प्यानः पीनः स्वेदः, अस्य स्वेदः तरलः नास्ति, स्थूलः अस्ति, पीनः अस्ति इति भावः। स्वाङ्गे तु नित्यं भवति व्यवस्थितविभाषाकारणात् पीनं मुखं, स्वेदः तु स्वाङ्गं न भवति खलु इति भेदः अत्र अवगन्तव्यः। सोपसर्गस्य न इत्यादि भाष्ये स्पष्टमिति कथयति। मूले पश्यन्तु, वार्तिकमस्ति खलु, सोपसर्गस्य न प्रप्यानः। सोपसर्गः यदि ओप्यायी धातुः अस्ति तस्य तु पी इति आदेशः निष्ठायां परतः न भवति इति भावः। एवं खलु। अग्रे पुनः वार्तिकम् अस्ति, आं पूर्वस्यां धूधसोः स्यादेव। कोऽर्थः? तत्र आं पूर्वस्य, आं पूर्वः यस्मात् सः आं पूर्वः, तस्य आं पूर्वस्य अन्धूधसोः, अन्धुश्च ऊधश्च, अन्धूधसी तयोः अन्धूधसोः। अन्धुशब्दः कर्कन्धुशकन्धु इत्यादिषु चर्चितः। ऊधसशब्दः कुण्डोऽग्नि इत्यादि रूपसाधनवेदायां चर्चितः, अतः अर्थं जानीमः। आं, तर्हि अन्ध्वर्थे ऊधोर्थे च गम्यमाने आङ्पूर्वकात् प्याय धातोः स्थाने पि इति आदेशो भवति इति भावः इति अर्थः। उदाहरणं किम्? आपीनः अन्धुः, आपीनम् ऊधः। आपीनः अन्धुना जलेन परिपूर्णः कूपः इति भावः। आपीनम् ऊधः नाम क्षीरेण पूरितम् ऊधः, एवं खलु इति अत्र विशेषः नास्ति इति कृत्वा व्याख्यात्रा तदिदं न व्याख्यातम्। अग्रे सूत्रम् अधुना पठनीयम्। तत्र मूले व्याख्यायाञ्च सूत्रं दृश्यते, षाष्ठमेव सूत्रं भवति, परन्तु प्यायः पी एतस्मात् दूरे भवति। चतुर्थपादस्य 95तमं सूत्रमस्ति, ह्लादो निष्ठायां। तदेव निष्ठासम्बद्धं यद्यद् अष्टाध्याय्यां यत्र यत्र वर्तते तत्सर्वम् एकत्र आनीय अत्र प्रकरणे पठन् अस्ति। अतः निष्ठा कृतप्रत्ययः खलु। अस्तु, ह्लादः इति पञ्चम्यन्तं, निष्ठायाम् इति सप्तम्यन्तं भवति। शेषपूर्णेन सूत्रे अर्थः उक्तः अस्ति, तद् व्याख्याता अपि कथयन् अस्ति, ह्रस्वस्यादिति शेषपूर्णमिदं।
नाम तत्र ह्लादधातुः यः वर्तते तस्य ह्रस्वः भवति, अचश्च इति उपतिष्ठते ह्रस्वश्रवणेन। कदा निष्ठासंज्ञकः प्रत्ययः यदा परतः भवति तदा। ह्रस्वः इति अर्थः कुतः लब्धः? तद्व्याख्यातः कथयन् अस्ति। खचि ह्रस्वः इत्यतस्तदनुवृत्तेरिति भावः। सम्यक् इति अस्ति। तत्र उदाह्रियते प्रह्लन्नः प्रह्लन्नः कथयति ह्लादी सुखे क्तः श्वीदितः इति नेट् हृदाभ्यां निष्ठातो नः पूर्वस्थितः इति नत्वं। नाम धातोः दकारस्यापि निष्ठा तकारस्यापि नत्वम् एकेनैव सूत्रेण भवति इति भावः। प्रह्लन्नः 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 इति उच्चारणं कर्तव्यं। समीचीनम्। अग्रिमसूत्रं प्रति व्याख्याता इङ्गितं करोति। द्यतिष्यति मूले सूत्रं पश्यामश्चेत् द्यतिष्यति मास्थामित्तिकिति द्यतिष्यति मास्थामित्तिकिति। सम्यक् द्विः पठितं मया। पदविभागं कृत्वा पश्यामः सूत्रं। द्यतिष्यति मास्थाम् इति प्रथमं पदं षष्ठीविभक्तेः बहुवचनान्तं भवति। द्वितीयं पदं भवति इत् इति प्रथमान्तं भवति। द्यतिष्यति मास्थाम् इत्। तृतीयं पदं भवति ति इति त् इत्येतस्य सप्तम्यन्तम् अस्ति। किति इति सप्तम्यन्तम् अस्ति। विग्रहं कुर्मः प्रथमस्य पदस्य। द्यतिश्च स्यतिश्च माश्च स्थाश्च द्यतिष्यति मास्थाः तेषां द्यतिष्यति मास्थाम् इति विश्वपाम् इति यथा भवति षष्ठी बहुवचने तद्वत् षष्ठी बहुवचनान्तमिदं। किति क इति यस्य सः कित् तस्मिन् किति इति पदद्वये अत्र समासः अस्ति। अस्तु व्याख्याता कथयति। अपि च इदं सूत्रं साप्तमिकं वर्तते, परन्तु तत्र चतुर्थाध्यायस्य 40 इदं सूत्रं भवति। सम्यक् श्रुतपूर्वम् अस्ति, परन्तु पठनं तु अधुना जायमानमस्ति। व्याख्याता कथयति येषां चतुर्णां द्वन्द्वात् षष्ठी। अस्तु दो अवखण्डने इत्यस्य द्यतीति निर्देशः। सम्यक् स्थिपानिर्देशः। शो अन्तकर्मणि इत्यस्य तु स्यतीति निर्देशः। इति किरीति छेदः। अस्तु इत्वेति मूले उक्तं खलु येषाम् इकारः अन्तादेशः स्यात् तदादौ किति। एवं खलु इति सूत्रार्थः। सर्वोऽपि अर्थः सूत्रे सन्निहितः वर्तते। किमपि अत्र अनुवृत्त्या ग्राह्यमिति नास्ति। अग्रे कथयति ईत्वेति मूले अस्ति खलु ईत्व अद्भावयोरपवादः। ईत्व दद्भावयोरपवादः। ईत्वं केन उमास्तागापाजाहाति संहति। एवं खलु। अपि च दद् केन दो दद्घोः। कथयति व्याख्याता गुमास्ता इति ईत्वस्य दो दद्घोः इति दद्भावस्य च यथासम्भवम् अपवादित्यर्थः। एवं खलु। कथयति दो धातोरुदाहरति। दो अवखण्डने यः स्थिपा निर्दिष्टः दैवादिकः। दित इति मूले अस्ति खलु दितः। नाम अत्र दो धातोः क्तप्रत्ययः भवति। आदे च उपदेशे इत्यनेन ओकारस्थाने आकारः भवति। सम्यक् इदानीं दो दद्घोः इत्यनेन दद्भावः प्राप्तः, परन्तु तत्र यदा घुसंज्ञकः जातः खलु आत्वानन्तरम्, अतः तं प्रबाध्य द्यतिष्यति मास्थामित्यनेन इत्वं भवति। दितः इति रूपं सिद्धं भवति। शो अन्तकर्मणि इत्येतस्य सितः प्रक्रिया समाना एव। एवं खलु। तर्हि अग्रिमः धातुः यः अस्ति
तद्धातुद्वारा यदि मा मा एतेन कः धातुः ग्राह्यः तत्र कथयति व्याख्याता इङ्गितं करोति मा माङ् मेति मेङ् इति मूले पश्यन्तु मा माङ् मेङः मितः मा माङ् मेङ् एते त्रयः धातवः अत्र गृहीतुं शक्याः मेङः एकारस्यापि आद्ये च उपदेशति इत्यनेन तत्र आत्वमेव भवति व्याख्याता कथयति गामादाग्रहणेषु विशेषः नाम गा मा दा ग्रहणेषु अविशेषः वर्तते नाम तत्सम्बद्धः अथवा तद्रूपाः सर्वेपि धातवः ग्राह्याः इति वचनात् इति भावः भाष्ये इदं वचनं भवति इति भावः गामादा तर्हि मा प्रसङ्गः अस्ति अत्र अतः मा इत्यपि गृह्यते माङ् इत्यपि गृह्यते मेङ् इत्यपि गृह्यते यतः तस्य एकारस्यापि आकारत्वेन मा इत्येव लभ्यते इति भावः तर्हि मा क्तप्रत्ययपरतः जतिसति मास्ताम् इत्यनेन इत्वं भवति मितः इति रूपं तत्र सिद्धं भवति समीचीनं स्था स्थितः स्थितं स्थितः स्थितम् इत्यादयः प्रयोगाः असकृत् क्रियन्ते अस्माभिः परन्तु तत्र इत्वव्यवस्था एतेन सूत्रेण अवगन्तव्या एवं खलु द्यतिस्यति मास्थां सम्पन्नम् अस्य सूत्रस्य उदाहरणानि सम्पन्नानि अग्रिमं सूत्रं प्रति व्याख्याता इङ्गितं करोति शाच्छोः इत्युक्त्वा मूले पश्यामश्चेत् सूत्रमस्ति शाच्छोरन्यतरस्यां सम्यक् सूत्रस्य पदपरिचयः आदौ प्राप्तव्यः शाच्छोः षष्ठी भवति समीचीनं तत्र पञ्चम्यर्थे षष्ठी भवति एषा तत्र शाश्च छाश्च शाच्छौ तयोः शाच्छोः एवं विग्रहः कर्तव्यः शोछो एतद्धातुद्वयमत्र विवक्षितं भवति तदेव व्याख्याता कथयन्नस्ति शोतनुकरणे छोछेदने अनयोः कृतात्वयोर्निर्देशः कथयति आम् अस्तु अन्यतरस्यां शाच्छोरन्यतरस्याम् अन्यतरस्यामिति सप्तमी विभक्तिप्रतिरूपकम् अव्ययं विकल्पद्योतकं तर्हि शो इत्येतस्य शितः शातः न आदेशोपदेशेन आत्वं भवति ततः विकल्पेन इत्वं व्याख्याता अर्थं कथयति खलु अनयोः इकारः अन्तादेशः वा स्यात् तादौ किति तिकिति इति गतसूत्रात् स्वीक्रियते अत्र ति अपि च किति अतः अयमर्थः लभ्यते सम्यक् शितः शातः छो इत्येतस्य छितः छातः धातोः अर्थं गृहीत्वा क्तान्तस्य नाम कस्मिन् अर्थे क्तप्रत्ययं भवन्तः अत्र विदधानाः सन्ति तदादाय पदस्य अर्थः निर्णेतव्यः एतावता अस्माभिः भावे आदिकर्मणि निष्ठावाच्या एतद् वचनद्वयेन क्तप्रत्ययस्य विधानं पठितं वर्तते सम्यक् तत्प्रत्ययसम्बद्धमेव सर्वं प्रपञ्चनमिदं क्व सेट्तुं क्व अनिट्तुं क्व वेट्तुम् इति सर्वं पठ्यमानमस्ति अस्माभिः अग्रे कथयति व्यवस्थितेति व्यवस्थितविभाषात्वात् व्रतविषये श्यतेर्नित्यं संशितं व्रतम् इति यतोहि व्यवस्थितविभाषा अस्ति खलु नाम विकल्पः नास्ति इति व्याख्याता कथयति एतच्च भाष्ये स्पष्टम् एवं खलु अग्रे कथयति सम्यक् सम्पादितम् इत्यर्थः किं शंसितं व्रतं नाम सम्यक्तया सम्पादितं शंसितो ब्राह्मणः एवं खलु इति अपि अत्र व्यवस्थितविभाषया नित्यतया व्रतविषये नाम व्रतानुचरितः ब्राह्मणः इति अर्थः व्रतविषये व्यवस्थितविभाषात्वात् नित्यमेव इत्वं भवति नित्यमेव एवं इटः इडागमसम्बन्धः नास्ति अस्य सूत्रस्य क्षन्तव्यः नित्यमेव इत्वं भवति शंसितं व्रतम् इति अन्यथा तु विकल्पेन भवति इति भावः संशितमित्यत्र समुपसर्गः अस्ति तावदेव धातुस्तु स एव शो इति सम्यक् इति
एतावान् विशेषः अस्मिन् सूत्रे भवति। अग्रिमं सूत्रमादाय वयम् अग्रिमे पाठे उपस्थिताः भविष्यामः। अद्यतनपाठः तावत् अत्रैव उपसंह्रियते। मङ्गलं कुर्मः। श्रौत्रारहन्ति चणैर्गुण्यैर्महर्षिभिरहर्दिवं तोष्टूयमानोऽप्यगुणो विभुर्विजयतेतरां। पूर्वार्धे कथितास्तुर्यपञ्चमाध्यायवर्तिनः प्रत्यया अथ कथ्यन्ते तृतीयाध्यायगोचराः। एवञ्च पूर्वकृदन्तप्रकरणस्यास्य 26 एष पाठः अस्माकं क्रमे सम्पन्नतां गतः। नमः सर्वेभ्यः श्रोतृभ्यः भवद्भ्यः।